वर्णिवेश रमणीय दर्शनम् मंदहास रुचिरा नाम्बुजं पूजितं सुरनरोत्तमेर मुदा धर्मनंदनमहं विचिन्तये धर्मनंदनमहं विचिन्तये। परमात्मानं प्रणम्य साप्ताहिक विषयः आत्मबलम्। एनम् आत्मबलम् इति विषयम् अवलम्ब्य पुनस्तावद् विविधानां श्लोकानां ये प्रमाण पुरस्कृताः श्लोकाः ये विविधाः श्लोकाः सन्ति तेषां श्लोकानाम् अत्र यथाशक्यं प्रतिपादनं, तान् श्लोकान् प्रतिपाद्य च तद्गतं संक्षेपतो अर्थं च प्रतिपाद्य विषय पुष्टिं कृत्वा अहम् उत्तरोत्तरं विषयपुष्टिमित्युक्ते आत्मबलविषयस्य विशदीकरणं तु न, किन्तु आत्मबल इत्यस्य प्रतिपादनं करोमि। सर्वप्रथमं अंगीकृतं स्वीकृतिनः परिपालयन्ति। स्वाभाविकतया यद् अंगीकृतं तद् अंगीकृतं स्वीकृतिनः परिपालयन्ति, अर्थात् यत् स्वीकृतं तस्य स्वीकृतस्य परिपालनं प्राणार्पणेनापि ते कुर्वन्ति, किन्तु विकृतिं ते न गच्छन्ति, परिवर्तिताः नैवत्ये न भवन्ति। उदयति यदि भानुः पश्चिमे दिग्विभागे प्रचलति यदि मेरु शीततां याति वन्ने विकसति यदि पद्मं पर्वताग्रे शिलायां न भवति पुनरुक्तं भाषितं सज्जनानां न भवति पुनरुक्तं भाषितं सज्जनानां। सज्जनैः यत् भाषितं तत् पुनरुक्तं न भवति, यतो हि अंगीकृतं स्वीकृतेन परिपालयन्ति। आत्मबलम् अत्र पुष्टिभूतम् अथवा आत्मबलस्य अत्र इङ्गितता स्वाभाविकतया। तथैव भर्तृहरिणापि नीतिशतके एकः श्लोकः, निन्दं तु नीति निपुणा यदि भास्तुवन्तु, नीति निपुणाः निन्दां कुर्वन्तु उत वा ते स्तुतिं कुर्वन्तु, लक्ष्मी समाविशतु गच्छतु वा यथेष्टं, लक्ष्म्याः आगमो भवेत् उत वा लक्ष्मीः गच्छतु, मास्तु चिन्ता। नीति निपुणाः निन्दां कुर्वन्तु वा स्तुतिं कुर्वन्तु,
कुर्वन्तु ते यथा कर्तुम इच्छन्ति ते तथा कुर्वन्तु। अद्यैव वा मरणमस्तु युगान्तरेव प्राणार्पणमपि यदि अद्य करणीयं चेत् भवतु मरणं, युगान्तरेपि अर्थात् कालान्तरे यदि मरणं भविष्यति चेत् भवतु, किन्तु न्यायात् पथः प्रविचलन्ति पदं न धीरा। यतो हि आत्मबलिनः कदापि पुनरुक्ताः न भवन्ति, अतः स्वाभाविकतया ये आत्मबलिनस्सन्ति ते दुःखं वा सुखं न गणयन्ति। जीवने सुखमागच्छतु वा जीवने दुःखम् आगच्छेत्, किन्तु यद् अङ्गीकृतं कार्यं तद् अङ्गीकृतं कार्यं ते परिपूर्णमेव कुर्वन्ति। ते मनस्विनः भवन्ति, कार्यार्थिनः भवन्ति, ते कदापि दुःखस्य सुखस्य चिन्तां न कुर्वन्ति, यतोहि आत्मबलिनः। क्वचित् पृथ्वी शय्यः क्वचिदपि च पर्यङ्कशयनः क्वचिच्छाकार क्वचिदपि च शल्यो धनरुचिः क्वचित् कन्धाधारी क्वचिदपि च दिव्यां वरधरो मनस्वी कार्यार्थी न गणयति दुःखं न च सुखं। यतो हि ते आत्मबलिनः। पृथ्वीशय्या भवेत् तदा पृथ्वीशय्योऽपि मनस्वी कार्यार्थी दुःखं सुखं न गणयति, पर्यङ्कशयनः अपि मनस्वी कार्यार्थी दुःखं सुखं न गणयति। शाकाहारः चलिष्यति, शल्योदनरुचिः चलिष्यति, कन्धाधारी चलिष्यति, दिव्याम्बरधरः चलिष्यति, यतोहि मनस्वी कार्यार्थी दुःखं सुखं तदर्थं न गणयति, कारणं मनस्वी कार्यार्थी आत्मबली। आत्मबलस्य तु बहु माहात्म्यं वर्तते, अत्यधिकं माहात्म्यं वर्तते। कदर्थितस्या पिहि धैर्यवृत्तेः न शक्यते धैर्य गुणः प्रमाष्टुम्। अधोमुखस्यापि कृतस्य वन्ने नादशिखायाते कदाचिदेव नादशिखायाते कदाचिदेव। धैर्यं तेन धैर्येण आत्मबलिनः कदर्थिताः अपि ते चिन्तां न कुर्वन्ति। उदाहरणमपि बहु सुन्दरं दत्तं, वह्नेः कदापि शिखा अधः न यान्ति, अधोमुखः कृतः वह्निः अपि स्वकीयाः याः शिखाः ताः शिखाः वह्नेः ऊर्ध्वमेव गच्छन्ति। यतोहि कदर्थितः दुःखितः पुरुषः अपि धैर्यवृत्तिं न त्यजति, यतोहि आत्मबली सः। अतः आत्मबलस्य परमावश्यकता, आत्मबलं तु स्वाभाविकं बहु परमावश्यकम्, अत्यधिकम् आवश्यकमिति। रत्निर्महार्हैः तुतुषुर्न देवा न भेजिरे भीम विषेण भीतिं सुदं विनान प्रययुर्विरामं न निश्चितार्थाद् विरमन्ति धीराः धीराः। आत्मबलिनः
निश्चितार्थात् न विरमन्ति, अयं पूर्वमेव श्लोकः विशदीकृतः, अतः नाधिकं सरलार्थश्च नाधिकं कथ्यते। तथैव प्रारभ्यते न खलु विघ्नभयेन नीचैः, प्रारभ्य विघ्नविहता विरमन्ति मद्या, विघ्नैः पुनः पुनरपि प्रतिहन्यमानाः, विघ्नैः पुनः पुनरपि प्रतिहन्यमानाः, प्रारभ्यमुत्तमजनाः न परित्यजन्ति। अत्रापि भेदः कृतः, उत्तमजनाः इत्युक्ते आत्ममलिनः जनाः, प्रारब्धं यत् कर्म तस्य कर्मणः ते त्यागं न कुर्वन्ति। अतः एव अस्माभिः प्राणजाय परवचन न जायि इति स्वाभाविकतया या उक्तिः, ताम् उक्तिं वयं स्मरामः चौपायी इति। तत्र कुमारसम्भवी क ईप्सितार्थ स्थिरनिश्चयं मनः, पयश्च निम्नाभिमुखं प्रतिपयेत्, पयश्च निम्नाभिमुखं प्रतिपयेत्। अनेन प्रकारेण आत्मबलविषयपरकाः ये श्लोकाः सन्ति तेषां विषये स्वाभाविकतया यत् निरूपणं कृतं तत्सर्वमपि निरूपणं यथा मतिः विदुषां चरणयोः प्रस्तौमि, नमस्करोमि च।